हरि ओम। नमः सर्वेभ्यः। महारथी नरसिंहकृष्ण। अद्य वयं मुद्रण द्वितीय मुद्रणं कुर्मः। MA संस्कृत कृते अस्माकं एका कक्षा अस्ति, प्रोजेक्ट् वर्क् इति। तत्र वयं अहं गोवर्धनलीलायाः व्याख्यानसहितं प्रदर्शनं करणीयम् आसीत्। पूर्वं प्रथममुद्रणे वयं तत्त्वविचाराः के इति चर्चितवन्तः। तस्मिन् नाम किमर्थं कृष्णकथा श्रवणं करणीयम् इति वयं चर्चितं खलु। गौड्य वैष्णव सिद्धान्तं आधारीकृत्य वयं चर्चा कृतवन्तः। इदानीं द्वितीयमुद्रणं कुर्मः। आदौ गोवर्धनगिरि अत्र तत्र शीर्षिका भवति गोवर्धनलीलायाः व्याख्यानसहितं प्रदर्शनं। प्रणति वेङ्कटयोगी महोदय। ओके, नाम आदौ वयं मङ्गलाचरणं कुर्मः। ओम अज्ञानतिमिरन्धस्य ज्ञानाञ्जनाशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपकदा मह्यं ददाति स्वपदान्तिकम्। हे कृष्ण करुणा सिन्धो दीनबन्धो जगत्पते गोपेश गोपिका कान्ता राधा कान्ता नमोस्तुते। तप्त कांचन गौरंगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्येव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवासदि गौर भक्त वृंदा। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। आदौ लीलाश्रवणं तत्र वयम् एतत् सर्वं चर्चितं। नाम गोवर्धनलीलायाः अंशाः के इति। तत्र प्रथमं सर्वे मिलित्वा नाम नन्दादयः गोपाः मिलित्वा गोवर्धनपूजा नाम इन्द्रपूजा कर्तुम् उद्युक्ताः भवन्ति। तत्र एव श्रीकृष्णः बलदेवेन सह वर्तते। सो प्रथमं श्रीकृष्णः नन्दं पृच्छति, नाम किमर्थम् एतद् यागं कुर्वन्तः भवान् सर्वे इति भवन्तः सर्वे इति पृच्छति। किमर्थं करणीयम् इति पृच्छति। नाम केन प्रयोजनेन कस्य कृते करणीयम् इति सर्वं। पश्चात् इन्द्र वदति, उत्तरं सम्यक्तया वदति। पश्चात् श्रीकृष्णः कर्ममीमांसा प्रतिपादनं कृत्वा इन्द्रपूजा मास्तु, सर्व पदार्थान् योजयित्वा वयं गोवर्धनपूजा एव कुर्मः इति पश्चात् वदति। तद् श्रुत्वा एतत् सर्वं श्रुत्वा इन्द्रस्य कोपः जायते। तदा सः वृष्टिः ददाति। गोपालान् रक्षितुं श्रीकृष्णः गोवर्धनम् उन्नयति। तस्मिन् अन्ते सर्वे आगताः गोपालाः सर्वे व्रजवासिनः आगच्छन्ति। एकत्र एव प्रेमरसायाः आदानं प्रदानं च भवन्ति। तदेव बहु सुन्दरा लीला अस्ति। एतद् संक्षेपेण। सो वयं व्याख्यानानि के अहं चितवती, तस्मात् एव एतत् चर्चा प्रचलति। एतदपि पूर्वमेव प्रदर्शितम्, अतः वेगेन गच्छामि। एक स्लैड् एव प्रदर्शयामि कण्टिन्यूयेशन् कृते। अग्रे
एते सर्वे व्याख्यानानि भवती वदति? न न सर्वं न, एकैकस्य कुत्रापि तत् अन्वयं कुत्र इति ज्ञात्वा किञ्चित् किञ्चित् एव वदामि। सर्वं कथारूपेण एव भवति, बहु सुन्दरतया भवति इति मम आशा अस्ति। भवन्तौ एव वक्तव्यम् अन्ते। सावधानतया शृणोतु, तदेव मम विज्ञप्ति। सो एतदपि वयं चर्चितं, नाम विहङ्गवीक्षणं कथं भवति इति। 24 अध्यायस्य तत्र आदौ श्रीकृष्णनन्दयोः इन्द्रपूजायाः विषये चर्चा भवति, 11 श्लोकपर्यन्तं। सो तदेव वयं तस्य इतोपि अन्तः गच्छामश्चेत् डिविजन् द्वयं भवति। प्रथमं 7 श्लोकाः पर्यन्तं श्रीकृष्णः पृच्छति, तदनन्तरं नन्दः उत्तरं वदति। अस्मिन् मुद्रणे केवलं वयं श्रीकृष्णः कथं पृच्छति, केन रीत्या पृच्छति इति एव वयं चर्चा कुर्मः। अग्रे मुद्रणे अग्रे आवश्यकं समयम् अस्ति चेत् वयम् अग्रे नेष्यामः। मुद्रणं नाम वीडियो रेकार्डिंग। श्रीकृष्णः पृच्छति, तत् चिन्तयतु। एतत् प्रथमश्लोकः भवति, एकैकः पठतु श्लोक एकं। महरती एतत् पठतु। श्रीशुक उवाच भगवानपि तत्रैव बलदेवेन संयुतः अपश्यन्निव सन् गोपान् इन्द्रयागकृतोद्यमान्। पुनः पठतु एकवारं। श्रीशुक उवाच भगवानपि तत्रैव बलदेवेन संयुतः अपश्यन्निव सन् गोपान् इन्द्रयागकृतोद्यमान्। एतद् भवति भावार्थः। बलदेवेन सह भगवान् अपि तत्र एव निवसन् गोपान् दृष्टवान्। ते इन्द्रयागस्य कृते प्रयत्नान् कुर्वन्तः सन्ति। अत्र चित्रे केवलं कृष्णबलरामयोः एव चित्रमस्ति। एतद् गोवर्धनस्य सम्बन्धः नास्ति, परन्तु गोवर्धने एव चित्रम् अस्ति। सो केचन अंशाः व्याख्यानात् अहं वदामि। गोवर्धनलीलायाः आरम्भसमये श्रीकृष्णस्य 8 वर्षीयः सः। श्रीकृष्णः 8 वर्षीयः। तस्य वयः किम्? 8 वर्षीयः। स्मरतु, अन्ते अभ्यासः भवति खलु, तदेव। पुनः एषा लीला वर्षान्ते भविष्यति, नाम वर्ष ऋतु समाप्तम्। इदानीं शरत्कालम् आरप्स्यते, तदा एतत् लीला प्रचलति। नाम गोवर्धनलीलायां इन्द्रः वृष्टि ददाति खलु, तद् अकालः वृष्टि भवति। नाम वर्षा ऋतु नास्ति तत्र, परन्तु कोपेन सः वर्षं ददाति, अतः तद्वर्षः अकालः वर्षः भवति। सो कदा लीला प्रचलति? वर्षान्ते शरत्काले। अपि तु तत्र कुत्र एतत् प्रचलति लीला? व्रजे एव। तत्र नाम तत्र अस्ति
तत्र अस्ति खलु, तत्र नाम श्रीकृष्णः व्रजे एव निवसन् गोवर्धनलीलायाः गोवर्धनलीला प्रचलति तत्र। नाम पूर्वस्मिन् अध्याये ब्राह्मणाः सन्ति खलु, ब्राह्मणाः ब्राह्मणपत्न्याः किमपि लीला भवति तत्र, कापि लीला भवति, तत्र ब्राह्मणाः आगत्य कृष्णं प्रति पूजां कुर्मः इति चिन्तयन्ति आदौ, परन्तु कंसभयेन न आगच्छन्ति, अतः ते तत्रैव सन्ति, परन्तु श्रीकृष्णस्य व्रजस्य प्रति बहु प्रीति अस्ति, अतः श्रीकृष्णः अपि तु बलदेवः व्रजं विहाय परित्यक्त्वा न गच्छतः, अतः तत्र नाम व्रजे एव एतद् लीला अभविष्यत्। सम्यक् वा? अग्रे नरसिंह पठतु। तदभिज्ञोऽपि भगवान् सर्वात्मा सर्वदर्शनः प्रश्रयावनतो पृच्छत् वृद्धानन्दपुरोगमान्। भावार्थः, ज्ञातं चेदपि सर्वज्ञ सर्वात्मा भगवान् नन्दादयः वृद्धान् पृष्टवान्, विनम्रेण पृष्टवान्, अति विनम्रेण पृष्टवान्। अत्र प्रश्रय अवनतः इति अस्ति खलु, नाम नमस्कृत्य विनम्रेण पृष्टवान् इति। ओके, केचन अन्य अंशाः सन्ति अत्र। अभिज्ञः अपि, अभिज्ञः नाम किम्? अभिज्ञः नाम पूर्वं किं जातं तत् सः जानाति। अभिज्ञः नाम पूर्वं ज्ञातवान् इति, परन्तु श्रीकृष्णस्य विषये सः तु सर्वज्ञः खलु, सर्वज्ञः नाम सर्वं जानाति। एकनिमिषम्, सर्वज्ञः नाम सः सर्वं जानाति, तथा चेदपि सः अपि तु पूर्ववर्ष दृष्टत्वात्, नाम पूर्वम् एतद् वर्षं दृष्टवान्, नाम इन्द्रपूजार्थक इति जानन् अपि, सः इन्द्रपूजा करोमि चेत् कुर्वन्तः चेतेव वर्षा भवति इति सः जानाति, पूर्वमेव जानाति, परन्तु सः पृष्टवान्, तदेव अग्रे भविष्यति। किमर्थं पृष्टवान् इति तत् सावधानतया शृणोतु। अपि तु अन्यत् पदं भवति सर्वात्मा इति। सर्वात्मा नाम सः परमात्मा खलु, सर्वदेहस्य अंतरात्मा, सर्वजीवस्य अंतरात्मा। यद्यपि अंतर्यामी रूपेण इन्द्रयागे सः एव प्रेरयति, नाम प्रेरणा कः ददाति? किमपि कर्तुं प्रेरणा भगवान् परमात्मा एव ददाति खलु। सः एव सर्वान् प्रेरयति, इन्द्रपूजा करोतु इति सः जानाति खलु, परन्तु सः पृष्टवान् किमर्थम् एतत् सर्वं कुर्वन्तः भवन्तः इति। किमर्थं पृष्टवान् इत्युक्ते व्याख्याने आचार्यैः वदन्ति लीला कौतुकार्थं, नाम लीलाकरणे बहु उत्साहः अस्ति तत्र तस्य। का लीला इत्युक्ते लीलाद्वयं। प्रथमं तु इन्द्रगर्वखण्डनं करणीयम्। इन्द्रस्य गर्वः अस्ति, ओ सर्वे मामेव पूजयन्ति, अहमेव भगवान् अस्मि। सः काले काले विस्मृतं भवति तस्य, नाम मम उपरि भगवान् अस्ति, तस्य अध एव अहं कार्यं कुर्वन् अस्ति इति सः काले काले समये सः विस्मरोति, विस्मरति।
अतः भगवान् श्रीकृष्णस्य गर्वं न रोचते, श्रीकृष्णाय गर्वं न रोचते, नाम दैन्य स्वभावः अस्ति चेत् बहु सन्तोषः, गर्वम् अस्ति चेत् वयं अपराधं कुर्मः खलु, अहमेव बलिष्ठः, अहमेव धनवान् इति अन्यान् वयं तुच्छतया पश्यामः। अतः परन्तु सर्वे भगवतः अंशाः एव खलु, नाम सर्वे वयं सर्वस्मिन् वयं भगवतः अंशान् एव पश्यन्ति चेत् तदेव साधु भवति, नो चेत् भेदभावाः पश्यन्ति चेत् तद् न सम्यक् भवति। अपि तु गर्वम् अस्ति चेत् इतोपि अपराधान् कुर्मः। अपि तु कृष्णस्य अन्यत् एक इच्छा अस्ति, सप्तरात्रपर्यन्तं प्रियजन सहवासेन विलासादिकं करणीयमिति। गोवर्धन लीला यथा सः उन्नयति तथा सप्तरात्रपर्यन्तं सर्वे आगच्छन्ति खलु तस्य अधः। किमस्ति? एकवारं शृणोतु प्रथमं। सो गोवर्धनं यथा सः उन्नयति तस्य अधः सर्वे आगच्छन्ति, सप्तरात्रपर्यन्तं सर्वे एकत्र एव सन्ति, तदा प्रेमविलासः भवन्ति खलु, नाम सख्य गोपाः सह गोपेभ्यः अपि तु सः अपि तु गोपाः सन्ति, तत्र गोप्याः सन्ति, नन्द यशोदादयः सन्ति, गोपाः अपि सन्ति, सर्वे मिलित्वा एकत्र एव सप्तदिनपर्यन्तं तत्र आदानप्रदान भवति, प्रेमरसायाः इति उक्तं खलु आदौ एव। सो एतद्वयं कृष्णस्य प्रश्नस्य पृष्ठभूमि अस्ति। किमर्थम्? एक्स्चेंज ऑफ लव। आदान नाम दानं, प्रदान नाम प्रतिदानं। एक्स्चेंज ऑफ लव, प्रेम भवति चेत् जनद्वयं न्यूनं भवेत् खलु, नाम तदेव। अत्र तु बहवः जनाः सन्ति, श्रीकृष्णः अस्ति, सर्वे तं इच्छन् तं प्रेम तस्य उपरि प्रेम अस्ति सर्वेषाम्, अपि तु तस्य अपि सर्वेषां कृते प्रेम अस्ति। अत्र स्मरतु, एतत् प्रश्नः अन्ते भविष्यति, किमर्थं श्रीकृष्णः पृष्टवान्, जानन्नपि किमर्थं श्रीकृष्णः पृष्टवान्, तत्र वक्तव्यं लीलायाः कौतूहलेन सः पृष्टवान्। लीलाद्वयम् अस्ति, एकं तु इन्द्रगर्वखण्डनम्, अपि तु सर्व व्रजवासिनः सह तेन सह तैः सह विलासं करणीयमिति, तदेव तस्य उद्देशः अस्ति। अन्तिमम् एतत् करणीयं, परन्तु सः पश्यति एते सर्वे गोपाः इन्द्रपूजा कर्तुम् उद्युक्तः। इदानीं तस्य बुद्धि चलति, इदानीम् अहं किमपि कृत्वा सर्वजनान् गोवर्धनपूजा कर्तुं प्रेरयामि इति सः इदानीं योजना करणीयं भवति। तदेव एतत् श्लोके भविष्यति आदौ। सः पृच्छति। अपि तु अन्यत् एक विषयमस्ति, गोवर्धनलीलायामेव प्रथमवारं श्रीकृष्णः राधाम् अपि तु गोपान् साक्षात् पश्यति। पूर्वं तु केवलं शृणोति, नाम राधा कोऽपि अस्ति, गोप्याः कोऽपि अस्ति इति। प्रथमवारं
सः पश्यति साक्षात्। अतः इतोपि कौतूहलम् अस्ति तस्य। नाम 8 वर्षीय खलु। शरद् काले एव अग्रे रासलीला अपि प्रचलति। अतः एषा लीला बहु किमर्थं प्रामुख्यता तस्य कृते, कृष्णस्य कृते गोवर्धन लीला करणीयम् इति बहु उत्साहः अस्ति तस्य। अपि तु चिन्तयतु एकं, भवन्तौ इदानीं 12 वर्षीयाः खलु। चिन्तयतु 11 वर्षीया। चिन्तयतु किमपि समये नाम पितरौ भवतः पितरौ कुत्रापि अन्यत्र गन्तव्यम् इति चिन्तितवन्तौ इति, नो चेत् किमपि अन्यान् क्रीणामि इति चिन्तितवन्तौ इति चेत्, परन्तु भवतः मनसि किमपि अन्यत् अस्ति। नाम अत्र नाम मायापुर न गन्तव्यं, डिस्नीलैंड गन्तव्यं, नो चेत् डिस्नीलैंड न गन्तव्यं, मायापुर गन्तव्यं, वृन्दावन गन्तव्यम् इति किमपि विपरीततया भवान् इच्छति चेत् कथं? डिस्नीलैंड किमस्ति? डिस्नीलैंड एक स्थलम् अस्ति खलु, तत्र दर्शने बहु सन्ति तत्र। नाम मिक्की मौस् तत्र विग्रहरूपेण तिष्ठन्ति, बहु जनाः गच्छन्ति आनन्दस्य कृते। वयं कदापि ओके, तद् इदानीं न उपयुज्य, सम्यक् नास्ति, अन्वय न भवति तत्र। तद् अन्ते कक्षान्ते वक्ष्यामि। किमपि स्थलमस्ति, नो चेत् चलनचित्रम् इति चिन्तयतु। भवान् चलनचित्रं द्रष्टुम् इच्छति, परन्तु पितरौ किमपि अन्यत्र नाम मन्दिरं गन्तुम् इच्छतः। सो भवान् कथं तं प्रेरयति, तान् प्रेरयति, मम उद्देशः एव करणीयमिति कथं प्रेरयति इति भवन्तौ अत्र ज्ञातुं शक्नुवन्ति। मारुति, अवगतं वा? सर्वे इन्द्रपूजा कर्तुम् उद्युक्तः, परन्तु कृष्णस्य उद्देशः का? सर्वे गोवर्धनपूजा करणीयम्। तत्पर्यन्तम् इन्द्रस्य कोपः भवति, वृष्टिः ददाति, अहं गोवर्धनम् उन्नयामि, तदा सर्वे आगच्छन्ति, अहं राधाराणी गोप्याः सर्वे आगच्छन्ति इति तस्य इच्छा अस्ति। एतत् सर्वं पश्यति सः, सर्वं दृष्ट्वा इदानीं योजना करोति, कथं करणीयमिति योजनां करोति। तदेव वयं पश्यामः अत्र। वदतु, कोऽपि पठतु। अहं पठामि। कथ्यतां मे पितः। वीडियो आफ् अस्ति मारुति। कथ्यतां मे पितः कोऽयं सम्भ्रमो व उपागतः, किं फलं कस्य वोद्देशः, केन वा साध्यते मुखः। सम्यक्तया गायतु, श्लोक अन्वयः भवति खलु। नाम कथ्यतां मे पिता कोऽयं सम्भ्रमो वा उपागतः। मीटर् कथम् अस्ति न जानामि। कथ्यतां मे पितः कोऽयं सम्भ्रमो वा उपागतः, किं फलं कस्य वोद्देशः, केन वा साध्यते मखः। सम्यक् अस्ति। भावार्थः मखः। शृणोतु। हे पितः, कः अयं सम्भ्रमः युष्माकम् उपरि आगतः? तस्य किं फलं? कस्य कृते केन साध्यते यज्ञः इति मह्यं वदतु। अवगतं वा किं पृच्छति? सो अत्र कथ्यतां मे इति श्रीकृष्णः वदति। सो श्रीकृष्णः वदति, सर्वे अन्ये जानन्ति, केवलं मया एव न ज्ञायते इति मां प्रति एव वदतु इति भावः।
कथ्यतां नाम वृद्धाः सर्वे अन्यजनाः सर्वे जानन्ति किमर्थम् एतत् सम्भ्रमः इति, परन्तु अहं न जानामि, अतः पिता मां प्रति एव वदतु इति वदति। अपि तु अन्यत् अस्ति, इन्द्रमखनिरसनार्थं सगर्वप्रौढोक्तिः इति। नाम भवान् नन्दः किम् अन्यं वदति चेत् प्रयोजनं नास्ति, मम कृते मह्यं वदति चेत् अहम् इन्द्रस्य यज्ञस्य भङ्गं कर्तुं अहं शक्तिशाली अस्मि, उद्युक्तः अस्मि, अतः मामेव वदतु। तस्य लक्ष्यं मखः नाम यज्ञः, यागः। अतः अन्यं वदति चेत् कोऽपि उपयोगः नास्ति, मामेव वदतु, यतोहि अहमेव इन्द्रमखनिरसनार्थम् उद्युक्तः अस्मि। अवगतं वा? अत्र कारणद्वयम् उच्यते। नाम प्रथमम् अस्ति सर्वे जानन्ति, अहं न जानामि, अतः वदतु। अपि तु सर्वे जानन्ति चेत् अपि कोऽपि प्रयोजनं नास्ति, यतोहि अहमेव इन्द्रयागस्य भङ्गं करणीयं, मया एव करणीयम्। अपि तु हे पिता इति सम्बोधना अस्ति अत्र। हे पिता इति सम्बोधनं सस्नेहसम्बोधनं, स्नेहयुक्तसम्बोधनं श्रीकृष्णस्य, यतोहि पिता अस्ति खलु, बहु स्नेहमस्ति अत्र। अपि तु सः स्नेहेन प्रेम्णा नन्दः न्याययथार्थकथनाय, नाम न्याययुक्तवचनं नन्द वदेतिति। नाम किमपि भवान् बालकः, ये न जानाति गच्छतु इति मा वदेत्। नाम न्याययुक्तेन सः नन्दः अपि उत्तरं दद्यात् इति सः हे पिता इति सम्बोधनं कृतवान्। चित्रं बहु सुन्दरम् अस्ति। बहु स्नेहः अस्ति खलु तत्र। अपि तु वः नाम युष्माकं। सो तद् अर्थः अस्ति तस्य उष्माकं सर्वेषाम् एव, न तु केषाञ्चित्। नाम तत्र सर्वे बहु कोलाहलं कुर्वन्तः सन्ति, नाम कोऽपि तूष्णीं न तिष्ठति, अतः सर्वेषाम् उपरि एतत् सम्भ्रमः आगच्छति, किमर्थम् इति। ओके, अग्रे सम्भ्रमः उपागतः केन? सो सम्भ्रमः नाम कोशे भविष्यति त्वराविशेषः, वैयग्र्यं। नाम त्वरा करोति चेत्, उत्सवः, कोऽपि उत्सवः अस्ति चेत् बहु इतस्ततः गच्छन्ति, एतद् योजनीयं, समये सर्वं भवेत् इति बहु टेन्शन् भवति खलु, तत् भवति त्वराविशेषः सम्भ्रमः। परन्तु व्याख्याने श्लेषे नाम द्वितीय अर्थे उक्तमस्ति सम्यक् भ्रम इति। अवगतं वा? सम्यक् भ्रम नाम सम्भ्रम नाम त्वराविशेषः इति कोशे अस्ति, परन्तु व्याख्याने सनातनगोस्वामी वदति सम्यक् भ्रम इति। नाम श्रीकृष्णस्य दृष्ट्या एते सर्वे इन्द्रपूजा कर्तुं भ्रम एव इति उद्युक्तः। एतत् सर्वं भ्रमां सम्भ्रमः नाम फेस्टिवल् अपि भवति। तदेव एकनिमिषम्, तदेव वदन्ती अस्मि खलु। प्रथम कोशे यद् अस्ति तदेव उत्सवः खलु, त्वराविशेषः वैयग्रं। परन्तु श्लेषे नाम द्वितीय अर्थे अन्यत् अर्थं भवति खलु पदानां।
श्लेषं रूपकम् एतत् सर्वं जानन्ति खलु तत्र मधु कोऽपि श्लोकः अस्ति अलङ्कार कोऽपि श्लोकः अस्ति खलु पठितं भवन्तौ किम् अस्ति तत् स्मरति वा दिस् वन् मेघे मागे तत् श्लोकं नास्ति तद् उदाहरणमस्ति वदतु उदाहरणं माघे माघे मेघे गतं गतं वयः। वयः माघमासे मेघमासे माघमासे मेघे काकः गतः अस्माकं माघकाव्ये मेघदूतकाव्ये च पठने वयः गतः ओके अवगतं खलु नाम एकस्मिन् वाक्ये एव बहवः अर्थाः भवितुम् अर्हति पदानामपि अर्थाः भवितुम् अर्हति खलु अतः आचार्येण उक्तं सम्भ्रमो नाम अन्यत् अर्थः भवति सम्यक् भ्रम इति नाम श्रीकृष्णस्य दृष्ट्या एतत् सर्वं भ्रम इति भासते तस्य नाम किमर्थं तदेव अग्रे वक्ष्यति खलु किमर्थम् एतत् सर्वं कुर्वन्तः सन्ति मास्तु एतत् सर्वं योजयित्वा गोवर्धनपूजा एव करोतु इति अवगतं वा अपि तु उपागतः इत्यपि बहु हास्यास्पदम् अस्ति उपागतः नाम दूरे स्थातुं योग्योऽपि समीपं प्राप्तः इति उपागतः नाम उपपतितः इति नाम हास्यास्पदं किमपि नास्ति अहं वदामि शृणोतु प्रथमं नाम एतद् इन्द्रयागः दूरे स्थापयितुं अर्हति परन्तु भवन्तः सर्वे उपरि स्थापयित्वा बहु तत्रैव मग्नाः आसन् अतः भासते भवन्तः उपरि एव आगच्छति इति नाम प्रथम प्रयारिटी अभवत् इति दूरे स्थातुं योग्योऽपि समीपं प्राप्तः इति अवगतं वा उपपतितः इति अपि तु केन इति पृष्टं केन नाम कर्तृकरणयोः प्रश्नः नाम कर्ता कः करणं कः साधनं किम् इति सः पृष्टवान् एतत् श्लोकं सर्वम् अवगतं खलु इदानीं सत्यतां मे पितः वदतु सम्भ्रमः किमर्थम् आगच्छति कुर्वन्तः केन इति एतत् केचन अंशाः व्याख्यानात् उद्घाटितम् अपि तु इदानीं बहु सम्यक् भवति इतः व्याख्याने बहु न्यायरूपेण प्रदर्शितं नाम प्रत्येक अंशं यत् श्रीकृष्णः वदति श्लोकरूपेण यदा वयं पठामः एतत् न ज्ञानं भवति एतस्य ज्ञानं न भवति परन्तु अस्मिन् रीत्या वयं पठामश्चेत् कथारूपेण भविष्यति बहु सम्यक् भवति नाम इदानीं चिन्तयतु एतत् श्वेतवर्णे यत् अस्ति तद् व्याख्यानस्य एव ओके तत् नन्दः पृच्छति ननु नाम पूर्वपक्षः नाम कोऽपि सिद्धान्त नाम कोऽपि प्रतिपादयति किमपि पूर्वपक्ष नाम ऑपोजिट किमपि अन्यत् पृच्छति खलु तद् डिफीट कर्तुं तद् भवति पूर्वपक्षः ओके सो नन्दः वदति इदानीं नन्दः वदति ननु बालकस्य तव किमेतत् प्रश्नेन तत्र नाम भवान् बालकः अस्ति किमर्थम् एतत् पृच्छति इति सः वदति चेत् तस्य उत्तरं श्रीकृष्ण एवं रीत्या ददाति एतद् ब्रूहि महान् कामो मह्यं शुश्रूषवे पितः अवगतं वा सो श्रीकृष्ण वदति मम कामः अस्ति काम नाम किम् अभिलाषा अस्ति
अभिलाष अपि तु उष्मदादीनां महान् कामो दृश्यते मम अपि कामः अस्ति यतोहि अग्रे एतद् लीला सर्वं करणीयं भवति खलु अतः मम अभिलाषा अपि अस्ति अपि तु भवन्तः सर्वे बहु इच्छया एतत् सर्वं कुर्वन्तः सन्ति भवन्तः कामः भवति इति दृश्यते अतः मां शुश्रूषवे नाम किम् शुश्रूषुः नाम शुश्रूषा नाम श्रोतुमिच्छा सन्नादि प्रत्यय सन् प्रत्यय श्रोतुमिच्छा शुश्रूषा सो यस्मिन् शुश्रूषा अस्ति सः भवति शुश्रूषुः पुल्लिङ्गे ओके सो श्रीकृष्णः आत्मानं शुश्रूषम् इति वदति शुश्रूषुं एतत् न्याय भवति शुश्रूषुं धर्मम् आब्रूयात् इति नाम कोऽपि श्रोतुम् इच्छा अस्ति चेत् कस्यापि तस्य कृते धर्मं वक्ष्येत् वदेत् धर्मविषये कोऽपि कस्यापि श्रोतुम् इच्छा अस्ति चेत् वक्तव्यं खलु वयं बालकः अस्ति न इति न वक्तव्यम् इति उपपादनार्थं श्रीकृष्णः वदति मह्यं चतुर्थी विभक्ति मह्यं शुश्रूषवे वदतु कथ्यतां ब्रूहि पूर्वस्मिन् श्लोके सः उक्तवान् कथ्यताम् इदानीं ब्रूहि इति द्विवारम् उक्तवान् किमर्थम् इत्युक्ते वदतु वदतु मम बहु कौतूहलम् अस्ति ज्ञातुम् इति वदने वदतु अग्रे सो सः नन्दा पृच्छति रहस्यत्वात् अनतिकोविद बालकादिषु वक्तुम् अनर्हम् नन्दा भवति सः भवान् बालकः अस्ति परन्तु एतत् रहस्यमस्ति सीक्रेट् अस्ति ये भवान् न अवगन्तुं शक्नोति अपि तु अनर्हः अस्ति इति नन्दा वदति चेत् तदा श्रीकृष्णः एतत् उत्तरं ददाति तत्र स्वस्य अतिकोविदत्वं द्योतयितुं नाम बहु बुद्धिमान् अस्ति इति वक्तुं श्रीकृष्णः वदति न हि गोप्यं हि साधूनां कृत्यं सर्वात्मनामिह अस्ति अस्वपरदृष्टीनाम् अमित्रो दास्तविद्विषाम् ओके एकवारं भवान् पठतु मारुति न हि गोप्यं हि साधूनां कृत्यं सर्वात्मनामिव अस्ति अस्वपरदृष्टा न हि गोप्यं हि साधूनां कृत्यं सर्वात्मनामिह अस्ति अस्वपरदृष्टीनाम् अमित्रो दास्तविद्विषाम् एकनिमिषम् भवती म्यूट् मध्ये अस्ति इदानीं सम्यक् अस्ति नरसिंह एकवारं पठति वा श्लोका न हि गोप्यं हि साधूनां कृत्यं सर्वात्मनामिह अस्ति इंटरनेट क्लेशः अस्ति इति भाति लास्ट लाइन पुनः वदतु नरसिंह
अस्ति अस्वपरदृष्टीनाम् अमित्रोदास्थ विद्विषम् एकनिमिषम् ओके 1 2 3 4 5 6 8 अत्र फ्लाश् लैट् मध्ये 17 अक्षराः सन्ति एतद् आर्यछन्दः इति मन्ये अहं न जानामि पुनः चर्चा अहं न जानामि पश्चात् पश्यामः अग्रे माता भविष्यामि एकनिमिषं प्रथम लैन् मध्ये 16 द्वितीय लैन् मध्ये 17 ट्यून् न भवति एतस्य सम्यक्तया नाम एतद् अनुस्वर भवति खलु शाम् इति तदपि कौण्ट् न कृतवान् अहं तत् कौण्ट् करोति चेत् 18 भवति 18 न 19 भवति ओके पश्चात् पश्यामः नरसिंह आम् अग्रे एतद् भवति सर्वात्मनां नाम सर्व आत्मतुल्याः येषाम् अत्र श्रीकृष्णः बुद्धिमान् बुद्धिमतां प्रदर्शयितुम् एतत् श्लोकः वदति एषः श्लोकः साधूनां विशेषणत्रयं वदति साधूनां विशेषणत्रयम् अस्ति प्रथमं भवति सर्वात्मनां नाम सर्वे आत्मतुल्याः पश्यन्ति नाम भेदाः न वदन्ति पश्यन्ति अपि तु सेकेंड द्वितीय विशेषणं भवति अस्वपरदृष्टीनाम् अस्वपरदृष्टीनां नाम स्वपरभेदरहिताः स्व नाम स्वस्य जनाः पर नाम परजनाः इति भेदरहिताः नाम मम बालकः अत्र स्मरति वा भगवद्गीतायां प्रथमश्लोकः किं भवति इति धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामकः पाण्डवश्चैव किं कुर्वते सञ्चयान् अत्र धृतराष्ट्रः किं वदति मामकाः पाण्डवाः नाम मम पुत्राः पाण्डवाः भेदं कृतं खलु मम पुत्राः दुर्योधनादयम् उक्तवान् पाण्डवां सेपरेट् उक्तवान् अतः एव भेदः कृतवान् परन्तु साधुजनाः तत्र न तथा न कुर्वन्ति अस्वपर दृष्टीनां तेषाम् ओके अपि तु अन्यद् विशेषणं भवति अमित्र उदास्त विद्विषां नाम मित्र उदासीन विदुषां भेदरहिताः नाम कोऽपि मित्र अस्ति कोऽपि उदासीन अस्ति नाम सौहृदं न दर्शयति परन्तु न्यूट्रल अस्ति सः अपि तु फ्रेंडशिप स्नेहं सुहृद्भाव सौहृदं विदुषां नाम विद्वान् तेषामपि उदासीन नाम मध्यस्थ नाम न्यूट्रल भवति खलु नाम किमपि वदतु पक्षद्वयम् अस्ति चेत् कोऽपि मध्ये तिष्ठति नाम गृहे पितरौ विवादं करोति चेत् भवान् किं माता पृच्छति खलु भवन्तं अङ्गीकरोति वा नरसिंह इति मारुति अङ्गीकरोति वा इति पिता पृच्छति भवन्तौ किं वदति अहं न जानामि भवन्तौ एव कोलाहलं करोति इति भवान् वदति खलु तद् भवति न्यूट्रल पोजिशन नाम कोऽपि पक्षं न स्वीकरोति उदासीन नाम न्यूट्रल मित्र उदासीन विदुषां नाम विद्वान् तेषामपि भेदरहिताः व्यवहाराः एव भवति नाम अत्र एकः श्लोकः अस्ति खलु भगवद्गीतायां स्मरति वा एतत् चित्रं स्मारयति किमिति किमपि अस्ति विद्या विनय सम्पन्ने ब्राह्मणे गविहस्तिनि निशेव
भागे च पंडिताः समदर्शिनः अवगतं वा? तदेव भवति। अतः चिन्तितवान् आदौ स्थापितवती। गज अस्ति, शुनकः अस्ति, पंडितः अस्ति, रेणुः अस्ति, विष्णुः अस्ति। सर्वेषां हसु अस्ति हसु। सर्वेषु सः परमात्मा विष्णुम् एव पश्यति। जीवा अपि भगवतः अंशः एव, अपि तु परमात्मा अपि अस्ति। अतः समानरीत्या पश्यति। सः एव विद्वान् भवति, साधु भवति। तथा एव श्रीकृष्णः चिन्तयतु, अष्टवर्षीय श्रीकृष्णः सर्वज्ञः, परन्तु कथं तस्य योजनां तस्य विचारं प्रतिपादयति इति चिन्तयतु। कथं नयति अग्रे डिस्कशन्, चर्चा इति न चिन्तयतु। बहु सम्यक् अस्ति खलु? अग्रे बहु रुचिकरम् अस्ति। अग्रे श्रीकृष्णः पृच्छति, अग्रे नन्दः वदति, वयं गृहस्थः साधवो भवितुं न शक्नुमः खलु, नाम वयं साधवः न, अतः भेदः कर्तुं शक्नुमः। अतः यदा भवान् उक्तं तथा कर्तुं न शक्नुमः इति वदति चेत् सः वदति, मयि एतद् गोपयितुं न युज्यते। किमर्थम् इत्युक्ते, उदासीनो अरिवद्वर्ज्य आत्मवत् सुहृद्युज्यते। नाम श्रीकृष्ण वदति, उदासीन अस्ति चेत्, नाम न्यूट्रल पोजिशन में अस्ति चेत्, मध्यस्थ अस्ति चेत् तं वर्जितुं शक्नुमः, परन्तु सुहृद् अस्ति चेत् आत्मवत् चिन्तनीयम्। सः वदति पुनः, अहं तु पुत्रः सुहृद सकाशात् अपि अन्तरङ्गः। सुहृद् एकस्तरे अस्ति, परन्तु पुत्रः इतोपि अन्तरङ्गः खलु, इतोपि डियर् अस्ति पुत्रः खलु। कोऽपि अन्यत् फ्रेंड आगत्य किमपि उक्त्वा गच्छति, तदेकम् अस्ति, परन्तु स्वस्य पुत्र एव वदति चेत्, माता एतत् मा करोतु, एतत् करोतु इति पुत्र एव वदति चेत् तद् इतोपि भारं वहति खलु। सः वदति, उदासीन अस्ति चेत् वर्जितुं शक्नोति, सुहृत् तथा न कर्तुं शक्नुवन्ति, यतोहि आत्मवत् चिन्तनीयं भवति तस्य कृते। परन्तु अहं तु पुत्रः अस्मि, सुहृद सकाशात् अपि अन्तरङ्गः, अतः मां गोपयितुं न युज्यते। सो तत् एवं रीत्या प्रतिपादयति। अग्रे बुद्धिमान् अस्ति। नन्दः अपि बुद्धिमान् अस्ति। अभी तु पश्यतु, एतद् व्याख्याने अस्ति, एतद् सनातन गोस्वामी व्याख्याने विश्वचक्रवर्ती व्याख्याने एतत् उद्धृता अस्ति। नाम किं नन्दः चिन्तयति तद् आधारीकृत्य कथं श्रीकृष्णः प्रतिपादयति इति। अवगतं वा? सः एव लिखितवान् वा? सः कुत्र पुस्तके कापी कृत्वा लिखितवान्? न, सः एव लिखितवान्। परन्तु सः कथं जानाति? एते सर्वे बहु किं भवति, तस्य योगबलम् अस्ति खलु, नाम ध्यानबलेन भक्तियोगबलेन सर्वं पश्यन्ति। गोलोके किं किं भवति, लीलाया सर्वे साक्षात् मनसि ते पश्यन्ति, हृदि पश्यन्ति, तद् आधारीकृत्य ते लिखन्ति। नाम महाभारतम् अपि तु भागवतं कोऽपि किमपि साधारणपुस्तकं न, किमपि नाम क्रियेटिव् कृत्वा किमपि न कृतम्।
एतत् साक्षात् रियलैजेशन् अस्ति। साक्षात् मुनिनः तपोबलेन सर्वं रिवील् भवति तेषां कृते। तद् दृष्ट्वा ते लिखन्ति। ओके, सो सनातन विश्वचक्रवर्ती ठाकुर महाशय उक्तं, ननु सत्यं प्राणादिक सुहृद्भवं भवान्, किन्तु बालोऽस्ति, मन्त्रेषु न योग्यः। पुनः एवमेव वदति, नाम सत्यं प्राणादिकः सुहृद् अस्ति भवान्, परन्तु बालः अस्ति, कथं सीक्रेट्स् मन्त्रं वदामि, रहस्यमिति पुनः पूर्वमुक्तं खलु, तदेव। इदानीं पश्यतु, श्रीकृष्णः एतत् श्लोकं वदति। एषः श्लोक एतं ज्ञात्वा भवान् वक्तुं शक्नोति वा? ज्ञात्वा च कर्माणि जनोऽयमनुतिष्ठति, विदुषः कर्म सिद्धिः स्यात्, यथा न विदुषो भवेत्। भावार्थः भवति, अयं जनः नाम जनः ज्ञात्वा अज्ञात्वा च कर्माणि अनुतिष्ठति। ज्ञात्वा कृतं चेत् फलं प्राप्नोति, अज्ञात्वा करोति चेत् तथा न। नाम किमर्थम् एतत् सर्वं करोति, ज्ञानमस्ति वा? नाम किमर्थं करोति इति किमपि ज्ञानमस्ति वा? अस्ति चेत् मां प्रति वदतु। अज्ञात्वा मा करोतु। अज्ञात्वा करोति चेत् फलं न लभ्यते, फलं न लभ्यते इति प्रतिपादयति। अत्र एक न्याय उक्तं व्याख्याने, ज्ञात्वा एव कर्म कर्तव्यं, न तु गतानुगतिको लोकः इति न्याय। गतानुगतिको लोकः नाम गतं नाम किमपि कृतं, कोऽपि किं तत् पिक्चर् किमस्ति? तदेव वर्णयन्ती अस्मि, शृणोतु। एकः किमपि करोति, सर्वे जनाः किमपि अज्ञात्वा तम् अनुपालयति। ब्लैंड फॉलोइंग इति कथ्यन्ते खलु। अज्ञात्वा गोट्स् यथा करोति तदा एव। एका शीप् नाम कूपे पतति चेत् सर्वे आगत्य पतन्ति खलु, किमपि न चिन्तयति। अतः एव तद्भवति गतानुगतिको लोकः। नाम एकः किमपि करोति चेत् अन्ये सर्वे अविचिन्त्य करोति। एतत् न्यायः अपि सावधानतया शृणोतु, अग्रे भविष्यति अभ्यासे। मारुति, एतत् न्यायः अस्ति एकः। तो गतानुगतिक लोक नाम न्याय नाम किम्? नाम एकः गच्छति, तं जनाः फॉलो कुर्वन्ति। अविचिन्त्य, अज्ञात्वा अविचिन्त्य अन्धेन फॉलो कुर्वन्ति चेत् तद्भवति गतानुगतिको लोकः। सो श्रीकृष्ण वदति, अज्ञात्वा मा करोतु, किमपि युक्ति अस्ति वा, किमपि शास्त्रबलम् अस्ति वा इति वदतु। सर्वे न्यायसूत्राणि, बहवः न्यायाः सन्ति तत्र। एतत् सर्वे न्यायसूत्राणि न, लौकिकन्यायाः इति कथ्यन्ते। अग्रे अपि तु अन्यः भवति। ननु वक्तृविशेषनिस्पृहा गुणगृह्या वचने विपश्चितः किरातार्जुनीय महाकाव्ये एतदुक्तमस्ति।
नाम किम् इति अहं वदामि। किरातार्जुनीय नाम तत्र द्रौपदी तत् सन्दर्भं भवति। तत्र द्रौपदी एतद् वदति, नाम कोऽपि गुणग्राही अस्ति चेत्, सः विद्वान् अस्ति चेत् सः गुणान् एव गृहीतव्यः, न तु कः वदति इति मा चिन्तनीयम्। नाम बालकः वदति चेदपि स्वीकरणीयं, न तु ओ बालकः वदति एतत् साधु न इति मा चिन्तनीयम्। सो वक्तृविशेषनिस्पृहा भवेत्, नाम वक्तृविषये कोऽपि स्पृहा न भवेत्। नाम एतद् पुरुष एव वक्तव्यं, स्त्री एव वक्तव्यं, वृद्ध एव वक्तव्यम् इति मा चिन्तयतु। कोऽपि साधु वदति चेत् तत् स्वीकरणीयं भवति इति तद् न्यायः भवति। परन्तु तेषां कृते कथं ज्ञायते साधु वा न वा? नरसिंह किम्? परन्तु जनानां कृते बालकः किम् उक्तमिति साधु वा न वा इति कथं ज्ञायते? कदापि ज्ञायते, नाम कदा ज्ञायते, परन्तु ते न अङ्गीकुर्वन्ति। मम इच्छा नास्ति चेत् मां बालकः अस्ति गच्छतु गच्छतु इति अहं प्रेषयामि, परन्तु अहम् अन्ते जानामि किं भवति, मनसि जानामि एषः बालः किम् उक्तं तत् साधु एव, परन्तु अहं कर्तुं न शक्नोमि। भवतः अनुभवः अस्ति खलु, नाम भवन्तः दोड्डप्पा अस्ति, सः स्मोक् करोति इति एकवारं भवान् एव पृच्छति चेत् स्मोक् मा करोतु, स्मोक् करोति वा इति पृच्छति चेत् सः जानाति, ओ एषः बालकः सम्यक् वदति, परन्तु अहं न कर्तुं शक्नोमि। स्मोक् न करोति, किमपि भवतु, करोति चेत् सः एकवारं भवान् एव उक्तं ओके, तथा भवति। ओके, एतत् न्यायः अवगतं वा? गुणग्राही नाम किम्? न, गुणान् एव गृह्णाति। यः गुणान् गृह्णाति, यः गुणान् एव गृह्णाति सः गुणग्राही भवति। सो एतद् एवं रीत्या श्रीकृष्ण वदति, अहमपि विचारितुं योग्यः अपि इति। अहं बालकः इति मा पुष् करोतु, मां त्यजतु, मया सह अपि विचारितुं योग्यता अस्ति। एतत् प्रतिपादितम् अग्रे। नन्दा वदति चेत्, ननु पूर्वतरैः अस्मदीयैः अन्यैः च यागः प्रवर्तितः, अधुना किं तत्र विचारणम्? नाम पूर्वतनैः कृतं, किमर्थम् अधुना इदानीमेव नूतनतया उद्घाटितं न खलु? पूर्वतनैः अन्यैः अपि कृतम् एवं रीत्या एव, अतः अधुना किमर्थं विचारणं करणीयम्? साधु वा? तदा चेत् श्रीकृष्ण वदति, श्लोकः अस्ति, तत्र तावत् क्रियायोगो भवतां किं विचारितः, अथवा लौकिकस्तन्मे पृच्छतः साधु भन्यताम्। सा वदति, तत्र तावत् भवतां यागः शास्त्रीय किम् अथवा लौकिकः, तत् मां सम्यक्तया वदतु।
सो न्यायेन प्रतिपादितम् अत्र श्रीकृष्ण अपि बहु न्याययुक्तेन मां वदतु नन्द एकदा पुरा तूष्णीं तिष्ठति अहं जानामि श्रीकृष्णः बहवः राक्षसान् मारितवान् बहु शक्तिशाली अस्ति इति गर्गमुनि उक्तवान् इति सः जानाति अतः तूष्णीं तिष्ठति श्रीकृष्ण पृच्छन् अस्ति वदामि वा न वा इति तूष्णीम् अस्ति परन्तु एवं रीत्या उक्त्वा श्रीकृष्ण प्रेरयति उत्तरं वदतु माम् आवश्यकं वदतु इति प्रेरयति दृढतया प्रतिपादयति न तु रोदने अहं वदामि नो चेत् अहं न सन्तुष्टः भवामि इति न न्यायेन प्रतिपादितम् न्याययुक्तेन प्रतिपादितम् सो अनेन तत्त्व अभिज्ञात्वं च सूचितम् निजोक्ति ग्रहणाय साधु सोपपत्तिकं यथा स्यात् नाम तस्य बुद्धिमन्तं तस्य बुद्धि कियती अस्ति इति प्रदर्शितं तत्त्वज्ञानमपि प्रदर्शितम् अतः मया सह चर्चितुं शक्नोति अहं जानामि एते सर्वे ये अंशान् एतत् सर्वे जानामि अतः मां प्रति वदतु इति सूचयति अपि तु श्रीकृष्ण यत् वदति तदपि ते सर्वे स्वीकरोति इति एतत् स्थापयति नाम अहं बालकः न अहं किमपि न वदामि बहु न्यायरूपेण न्यायेन न्याययुक्तेन प्रतिपादयामि इति सः दृढतया स्थापयति अग्रे वयं कुत्र स्मः एतदेव सः एकादश श्लोकपर्यन्तं श्रीकृष्णनन्दयोः इन्द्रपूजया विषये संवादः आसीत् तस्मिन् श्रीकृष्ण पृच्छति एतदेव समाप्तम् इदानीम् अग्रे नन्दः उत्तरं वदति तद् भवति अग्रिममुद्रणे तदेव अपि तु विहङ्गवीक्षणं कुर्मश्चेत् श्रीकृष्णनन्दयोः इन्द्रपूजायाः विषये संवादः अपि तु अग्रे एतत् सर्वं भविष्यति मुद्रणे वा किमपि गृहे वा किमपि कुर्मः इदानीम् अभ्यासः करिष्यामः श्रीकृष्णस्य वयः किम् श्रीकृष्णस्य वयः 8 एषा लीला कस्मिन् काले कुत्र अभवत् एषा लीला वर्षान्ते शरद मासे शरत्काले एकैकं वदतु नरसिंह एकैकं वदतु इदानीं महारथी उक्तवान् खलु नेक्स्ट भवान् वदतु नरसिंह श्रीकृष्ण सर्वज्ञ चेदपि किमर्थं यागस्य विषये पृष्टवान् एतद् लीला कर्तुम् इच्छा अस्ति अतः पृष्टवान् लीला द्वयम् अस्ति खलु के ते प्रथमं किं तस्य उद्देशः इन्द्रस्य अहङ्कारं नाशयितुं द्वितीयं गोप्यान एतद् गोप्यस्य सविधे गोप्यानां सविधे एक्सचेंज कर्तुं
ప్రేమరస ఆదన ఆదన ప్రేమరస ఆదాన ప్రదానం. ఆదానప్రదానం. ఓకే, నెక్స్ట్. మారుతి వదతు. సంభ్రమో నామ కः? సంభ్రమः కోశే సంభ్రమः नाम उत्सवः. अन्यः अर्थः अस्ति सम्यक् भ्रमः, सम्यक्तया भ्रमः. सम्यक् अस्ति खलु? अपि तु नरसिंह, साधूनां कति विशेषणानि उक्तानि? साधूनां तिस्रः विशेषणाः त्रयः त्रीणि विशेषणानि उक्तानि. एकं किमपि स्मरति चेत् वदतु मारुति. ते किं वदन्ति, सर्वत्र सर्वेषु देवाः सर्वेषु देवाः सन्ति इति, सर्वेषु जनेषु परमात्मा वदति. नो, भेदभावाः न कुर्वन्ति. भेदभावाः न कुर्वन्ति, अपि तु आत्मवत् पश्यन्ति. प्रथमं भवति आत्मवत् पश्यन्ति सर्वेषाम्. अपि तु किं भवति, सर्वात्मनाम्, अपि तु अस्वपरदृष्टीनाम्, अपि तु अमित्र उदास्त विद्विषाम्. नाम स्वरपरभेदा न कुर्वन्ति. सर्वेषाम् आत्मवत् पश्यन्ति. अपि तु मित्र उदासीन विदुषां मध्ये अपि भेदाः न कुर्वन्ति. तत् कष्टमेव. अतः कति इत्येव पृष्टं, नाम साक्षात् न पृष्टं. किमर्थं एतदपि बहु इण्ट्रेस्टिङ्ग् अस्ति. किमर्थं श्रीकृष्णः एवम् उक्तवान्, उदासीनो अरिवद्वर्ज्यः आत्मवत् सुहृत् उच्यते? सः नन्दमहाराजं पैसिफै कर्तुम् उक्तवान्. नो, सः वदति उदासीन अस्ति चेत् तं वर्जनीय भवति, परन्तु सुहृद् अस्ति चेत् आत्मवत् स्वीकरणीय भवति. नाम सर्वे विषयान् वक्तव्यं भवति. परन्तु अहं पुत्र अस्ति चेत् तम् आत्मवत् सर्वविषयान् वक्तव्यं भवति. वर्जयितुं शक्यते. परन्तु अहं तु पुत्रः, सुहृदपेक्षया इतोपि अन्तरङ्ग खलु. अतः गोपयितुं न शक्नोति. सर्वे वक्तव्यं, सर्वान् विषयान् वक्तव्यम्. अवगतम् इदानीम्? अपि तु न्यायकः वदतु. गतानुगतिको लोकः इति न्यायकः. गतानुगतिको लोकः इति न्यायः तत् किम्, एकः जनः यदा किमपि करोति तदा अन्याः जनाः तम् अन्धया अनुसरन्ति, तम् अज्ञानतया अज्ञात्वा अनुसरन्ति. सम्यक् भवति, सम्यक्. अपि तु मारुति वदतु. वक्तृविशेषनिस्पृहा गुणगृह्यो वचने विपश्चितः न्यायकः. न जाने. नाम कोऽपि वदति चेत् तस्य वचने गुणाः अस्ति चेत् स्वीकरणीय भवति. न तु एषः बालकः उक्तवान्, एषः स्त्री उक्तम् इति न चिन्तयतु. नाम वक्तुः गुणः अस्ति चेत् तत् वक्तव्यम्. न वक्तुः
वक्तुः कः का इति न चिन्तयतु, मा चिन्तनीयं, परन्तु तस्य वचने गुणाः अस्ति चेत् तत् ग्राह्यं गृहीतव्यः। कोऽपि वा वदतु, कोऽपि वा वदतु, कः वदति इति मा चिन्तनीयं। सः बालकः वा, सः वृद्धा वा, सः नाम भक्तः वा अभक्तः वा इति मा चिन्तयतु, परन्तु तस्य वाक्ये किमपि साधुत्वम् अस्ति, मम उपयोगः अस्ति चेत् तत् स्वीकरणीयं भवति। न तु ओ एषः मम एनिमि अस्ति, सः किमपि वदति अहं न चिन्तयामि इति मा। तत्र किमपि उपयोगम् अस्ति चेत् तत् स्वीकरणीय भवति। अतः वक्तृ निःस्पृहा भवेत्, नाम वक्तृ कः इति मम कोऽपि स्पृहा नास्ति, एषा एव भवेत्, एषा एव भवेत् इति नास्ति। नाम भवन्तौ किमपि कदापि एतत् कुर्वन्तौ वा? नाम माता वदति चेत् एव करोमि, पिता वदति चेत् न करोमि, तत्र एव तत्र कुर्वन्ति वा? तदा एव कोऽपि साधु वदति चेत् स्वीकरणीय भवति, कः वदति इति मा चिन्तनीय भवति। तदेव एतत् किञ्चित् कठिन एव भवन्तः स्तरे, परन्तु रिविजन् कृतं खलु, तत् साधु एव। अग्रे समापयामः। श्रीकृष्णार्पणमस्तु। अन्ते यदा श्रीकृष्ण गोवर्धनं धरति, पुनः सः एव बृहत् रूपेण आगत्य सर्वान् खादन्ति, सर्वान् योजितान् भोजनं खादन्ति। अनियोर् इति पुनः पृच्छति। एषा कथा विषये अपि भवन्तौ वक्तव्यम्, अनियोर् इति, इतोपि आवश्यकम् इति आवश्यकम् इति। इतोपि भवतु। इदानीं शान्तिमन्त्रम् उक्त्वा वयं समापयामः। ॐ सहना भवतु, सहनौ भुनक्तु, सह वीर्यं करवावहै, तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।